श्रीरङ्गनाथपादुकासहस्रं पद्धति 32 फलपद्धतिः अनुष्टुप् उपाख्यादां तथात्वेन वसिष्ठाद्यैर्महर्षिभिः उपायफलयो काष्ठामुपास्ये रामपादुकां वसन्तमालिका निविशेयनिरन्तरं प्रतीतस्त्रिदशानां विभवं तृणाय मत्वा सविधे तव देवि रङ्गभर्तुः पदलीलाकमलं समुद्वहन्त्याः किमहं मणिपादुके त्वया मे सुलभे रङ्गनिधौ श्रियासनाथे करणानि पुनः कदर्थयेयं कृपणद्वारदुरासिकादिदुःखैः सकृदप्यनुभूय रङ्गभर्तुस्त्वदुपश्लेषमनोहरं पदाब्जम् अपुनर्भव कौतुकं तदैव प्रशमं गच्छति पादुके मुनीनाम् अपरस्परपादिनाममीषामनिदं पूर्वनिरूढसन्ततीनां भरतव्यसनादनूनसीम्नां दुरितानां मम निष्कृतिस्त्वमासीः त्वदुपासनसम्प्रदायविद्भिः समये सात्वदसेविते नियुक्ताः भरतव्रतिनो भवाम्बुराशिं कतिचित् काञ्चनपादुके तरन्ति अलमच्युतपादुके यथावद्भवति यच्च पदं त्वदेकधार्यम् इतरेतरभूषितं तदेतद्वितयं संवननाय चेदसो नः उपजाति अनन्यसामान्यतया मुरारेरङ्गेष्ववाप्तेषु किरीडमुख्यैः पादावनित्वं निजमेव भागं सर्वात्मसाधारणतामनैषीः समाश्रितानां मणिपादुके त्वां विपश्चितां विष्णुपदेऽप्यनाष्ठा कथं पुनस्ते कृतिनो भजेरन्वासादरं वासवराजधान्याम् विमृश्य रङ्गेश्वरपादरक्षे वारक्रमं नूनमवारणीयं पद्माग्रहेऽपि स्पृशदी प्रतीता स्थूलेन रूपेण वसुन्धरा त्वाम् प्रमिदाक्षरा अभिरक्षसि त्वमनपायनिधिं मणिपादुके मधुभिदश्चरणम् अद एव देवि तदनन्यधना शिरसा वहन्ति भवतीं कृतिनः पुष्पिताग्र पदयुगमिव पादुके मुरारेर्भवति विभूतिरकण्टका त्वयैव कथमिव हृदयानि भावुकानां त्वदनुभवादुपजातकण्टकानि वसन्ततिलकम् ज्ञानक्रिया भजनसीमविदूरवृत्तेर्वैदेशिकस्य तदवाप्तिकृतां गुणानां मौलौ ममासि मधुसूदनपादुके त्वं गङ्गेव हन्तपतिता विधिनैव पङ्गोः रङ्गेश्वरस्य यदीयं मणिपादरक्षे पादारविन्दयुगलं भवती समेतं पुंसामुपोषितविलोचनपारणार्हं
क्षीरं तदेतदिह शर्करया समेतम् कामादिदोषरहितं त्वदनन्यकामाकर्मत्रयोदशविधं परिशीलयन्तः पादावने त्वदनुषङ्गविशेषदृश्यमेकान्तिनः परिचरन्ति पदं मुरारेः मौलौ स्थिता मखभुजामथवा श्रुतीनां तद्रङ्गराजचरणावनिवैभवं ते अस्मादृशामपि यदि प्रथितं तदस्यात् सौलभ्यमं पतदितं तव सार्वभौमम् स्वप्नेऽपि चेत्त्वमसि मूर्धनि सन्निविष्टा नम्रस्य मे नरकमर्दनपादरक्षे स्थाने तदेतदिह देवि यतः समाधौ सन्दो विदुस्तमपि तादृशबुद्धिगम्यं बद्धाञ्जलिः परिचरन्नियमेव रङ्गे विश्राणिताच्युतनिधिं मणिपादुके त्वां कस्यापि कूणितदृशो धनिनः पुरस्तादुत्तानयेय न कदापि करं विकोशम् त्वय्यर्पितेन चरणेन सदध्वभाज्यः पादावनिप्रथितसात्विकभावदृश्याः रङ्गेशवद्विदधदे मुहुरङ्गहारान् रङ्गे महीयसि नटा इव भावुकास्ते येन स्थिता शिरसि मे विधिनाधुना त्वं तेनैव देवि नियतं मम साम्बराये लक्षीकरिष्यसि पदावनिरङ्गनाथं लक्ष्मीपदाम्बुरुहयावकपङ्कलक्ष्यं मालिनी हरिचरणसरोजे भक्तिभाजां जनानामनुकरणविशेषैरात्मनैवोपहास्यं परिणमयदयार्द्रा पादुके तादृशं मां भरदपरिषदन्तर्वर्तिभिः प्रेक्षणीयम् दुरितमपनयन्ती दूरतः पादुके त्वं धनुजमधनलीलां देवता मानयन्ती अनितरशरणानामग्रिमस्यास्य जन्तोरवशकरणवृत्तेरग्रतः सन्निधेयाः चरमनिगमगीते सप्ततन्तौ समाप्ते निजसदनसमीपे प्रापयिष्यन् विहारं ज्वलनमिव भवत्योः सम्यगारोपयेन्मां प्रथमवरणवश्यः पादुके रङ्गनाथः पुनरुदरनिवासच्छेदनं सह्यसिन्धोः पुलिनमधिवसेयं पुण्यमा ब्रह्मलाभाद परिणमदि शरीरे पादुके यत्र पुंसां त्वमसि निगमगीता शाश्वतं मौलिरत्नम् बहुविधपुरुषार्थग्रामसीमान्तरेखां हरिचरणसरोजन्यासधन्यामनन्यः भरतसमयसिद्धां पादुके भावयंस्त्वां शतमिह शरदस्ते श्रावयेयं समृद्धिं तिलकयसि शिरो मे शौरिपादावनित्वं भजसि मनसि नित्यं भूमिकां भावनाख्यां वचसि च विभवैः स्वैर्व्यक्तिमिद्धं प्रयादा
तदिह परिणतं मे तादृशं भागधेयम् अजनिषिचिरमादौ हन्तदेहेन्द्रियादिस्तदनु तदधिकः सन्नीश्वरोऽहं बभूव अथ भगवद एवा भुवमर्धादिदानीं तव पुनरहमासं पादुके धन्यजन्मा मन्दाक्रान्ता त्वय्या यत्तौ भगवति शिला भस्मनोः प्राणदानां दास्त्रीबालं प्रथितविभवौ पादपद्मौ मुरारेः तामेवाहं शिरसि निहितामद्य पश्यामि दैवादात्माधारां जननि भवतीमात्मलाभप्रसूतिम् शिखरिणी कथङ्कारं लक्ष्मीकरकमलयोग्यं निजपदं निदध्याद्रङ्गेशकुलिशकठिनेऽस्मिन्मनसिनः न चेदेवं मध्ये विशदि दयया देवि भवती निजा कान्तिक्षुण्णस्मरशरशिखा कण्टकततिः मन्दाक्रान्ता क्रीडालौल्यं किमपि समये पादुके वर्जयन्ती निर्वेशं स्वं दिशसि भवती नाथयोः श्रीधरण्योः मामप्येवं जनय मधुजित्पादयोरन्तरङ्गं रङ्गं यासौ जनयसि गुणैर्भारती नृत्तरङ्गम् वसन्तमालिका इति रङ्गधुरीणपादुके त्वं स्तुतिलक्षेण सहस्रशो विमृष्टा सफलं मम जन्म तावदेदत्यधिहाशास्यमदः परं किमेतत् वसन्ततिलकम् मादस्वरूपमिव रङ्गपदेर्निविष्टं वाचामसीमनि पदावनि वैभवं ते मोहादमिष्टुदवदो मम मन्दबुद्धेर्बालस्य साहसमिदं दयया सहेथाः ये नाम भक्तिनियता कवयो मदन्ये मादस्तुवन्ति मधुसूदनपादुके त्वां लप्स्ये गुणांशविनिवेशितमानसानां तेषामहं सबहुमानविलोकितानि सङ्कर्षयन्ति हृदयान्यसदां गुणांशे सन्तस्तु सन्तमपि न प्रथयन्ति दोषं तद्रङ्गनाथचरणावनिते स्तुतीनामेकापरं सहसतोरिह साक्षिणी त्वम् इत्थं त्वमेव निजकेलिवशादकार्षीरिक्ष्वाकुनाथपदपङ्कजयोरनन्या स्वीयं पदावनि मया सुमहच्चरित्रं सीदेव देवि सहजेन कवीश्वरेण मालिनी पृथुकवदनशङ्कस्पर्शनीत्या कदाचिच्चिरसि विनिहिताया स्वेन भूम्ना तवैव स्तुतिरियमुपज्ञादा मन्मुखे नित्यधीयुः परिचरणपरास्ते पादुके पास्तदोषाः शिखरिणी यदि स्फीदा भक्तिः प्रणयमुखवाणी परिपणं पदत्राणस्तोत्रं हृदि बिभृदरङ्गक्षिदिभृदः निरुन्मादो यद्वा निरवधि सुधा निर्झरमुचो वचो भङ्गीरेदा न कथमनुरुन्धे
सहृदयः गीति जयति यदि राजसूक्तिर्जयति मुकुन्दस्य पादुकायुगली तदुभयधनास्त्रिवेदीमवन्ध्ययन्तो जयन्ति भुवि सन्तः इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे फलपद्धतिद्वात्रिंशी। ॐ